ओम नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता श्लोकहरू अतः द्वितीय अध्याय गीताको स्वारसञ्चे। संजय उवाच तं तथा कृपयाविष्टं श्रुपूर्णकुलेक्षणं विषिदन्तमिदं वाक्यमुवाच मधुसूदनः। श्री भगवानुवाच कुतस्त्वा कस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्ट्यं यस्वर्ग्यं कीर्तिकरमर्जुन। क्लैव्यं स्मगमपार्थः नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तपः। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदनः इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपि इह लोके हत्वार्थकामास्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरप्रक्थितान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्ते वस्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहस्तस्वभावः पृच्छामि त्वां धर्मसमुड्डच्यताः यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधि मां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृदं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यान्न वशोस्तस्त्वं प्रज्ञावदां सभाससे गतासु न गतासुंश्च नानुशोचन्ति पण्डिताः। न त्वैवाहं जातु नाशं न त्वां नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयं मतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगामपायिनो नित्यास्तां स्थितिच्छस्व भारत। यं हि न व्यथ्यन्त्यते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं स्वमृतत्वाय कल्पते। न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्तनयोस्तत्त्वदशिर्भिः। अविनाशी तु तद्विद्भिः येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कच्चित् कतुर्महर्ति। अन्तवन्त इमे देहा नित्यस्त्युक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्धूयस्व भारत। येनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानितो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्ते हन्यमाने शरीरे। वसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यपो न शोष्यति मारतः। अच्छेद्यो यमदाह्यो यमक्लेद्यो शोष्यैव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः।
अव्यक्तो यमचिन्त्यो यम अविकार्यो यमुच्यते तस्मादेवं विदित्वैनं नानो शोचितुर्महर्षि। अथः चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वां महाबाहो नैनं शोचितुर्महर्षि। जातस्य हि ध्रुवो मृत्युध्रुवं जन्म मृत्यस्य च तस्मादपरिहार्यर्थे न त्वां शोचितुर्महर्षि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिद्देनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वा येनं वेद चैव कश्चित्। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुर्महर्षि। स्वधर्ममपि चाभ्यच्य न विकम्पितुर्महर्षि धर्मद्धिः युद्धाश्रयोऽन्त्यः क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्। अतः त्यक्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते। भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वां बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्य वादांस्तबाहुन् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं निकुम्। हतो वा प्राप्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। समदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। ये खाते विहिता संख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहाभिक्रमणा स्वस्ति प्रत्यवायो न विद्यते स्वल्पमवश्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्तास्सह बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः। कामात्मनः स्वर्गपराः जन्मकर्मफलप्रदं क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानां तया प्रहृतचेतसां व्यवसायात्मिकाः बुद्धि समाधौ न विधीयते। त्रैगुण्यविषयभेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्योत्स्थो निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्रह्मणस्य बीजान्नतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफले हेतुर्भुर्मा ते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्मणि सङ्गं त्यक्त्वा धनञ्जय सिद्धियसिद्ध्योः समो भूत्वा समस्त्वं योगोच्यते। दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जयः बुद्धौ शरणमविच्य कृपणाः फलहेतवः। बुद्धियुक्तो जहातिह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्।
यदा तो मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। श्रुतिविपत्तिपन्ना ते यदा स्थास्यति निश्चला समाधावच्चला बुद्धिस्तदा योगमवाप्यसि। अर्जुन उवाच स्थितिः प्रज्ञस्य का भाषा समाधिस्थस्तस्य केशव स्थितिधिः किं प्रभाषेत किमाशित व्रजेत किम्। श्री भगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येत्वात्मनः तुष्टं स्थितिप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नः सुखेषु विगतस्प्रियः वीतरागभयक्रोधः स्थितिधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मोऽङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं द्वेष्टा निवर्तते। यततो ह्यपि कौन्तेयः पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायेतो विषयांस् पुंसः सङ्गस्ते सुपजायते सङ्गास्तसञ्जायते कामः कामात् क्रोधोऽभिजायते। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभंस्रात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियश्चरन् आत्मवश्यैर्विद्धेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यसु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भावयः शान्तिरशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरतिं प्रज्ञां वायुर्नावमिवाम्भसि। तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। यनिशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत्कामायां प्रविशन्ति सर्वे स शान्तिमाप्नोति न कमाकाम्। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। येषा ब्राह्मी स्थितिः पार्थः नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमिच्छति। इस प्रकार श्रीमद् भगवत गीता ग्रंथ अंतर्गत गीता को सार संक्षेप शीर्षक 2 अध्याय को भक्ति वेदांत तात्पर्य समाप्त भयो। धन्यवाद।